శ్రీగణేశాయ నమః. శ్రీసరస్వత్యై నమః. శ్రీగురుభ్యో నమః. శ్రీమన్నారాయణీయం 27వ దశకము. శ్రీమన్నారాయణీయం సప్తవింశతితమం దశకం. కూర్మావతార వర్ణనం. दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं काक्षान्तिस्त्वदितरदेवतांशजानाम् दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं काक्षान्तिस्त्वदितर देवतांशजानाम् शापेन प्रथितजरेऽथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवा निर्वाणप्रभवसमं भवन्तमापुः शापेन प्रथितजरेऽथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवा निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरं तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथितेति पर्यशास्त्वं ब्रह्माद्यैस्तुतिमहिमा चिरं तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथितेति पर्यशास्त्वम् सन्धानं कृतवति दानवैः सुरौघे मन्धानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयः पयोधौ सन्धानं कृतवति दानवैः सुरौघे मन्धानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयः पयोधौ आधाय द्रुतमथवासुकिं वरत्रां पाथोदं विनिहितसर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोत्सुरारीन् आधाय द्रुतमथवासुकिं वरत्रां पाथोदौ विनिहितसर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोत्सुरारीन् क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषीः कमठतनुं कठोरपृष्ठां क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषीः कमठतनुं कठोरपृष्ठाम् वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्बोधे क्वतरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथमुन्निनेथा वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्बोधेः कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथमुन्निनेथा उन्मग्ने झटिति तदाधराधरेन्द्रे निर्मेदुद्धृढमिति मिह सम्मदेन सर्वे आविश्यद्वितीयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उन्मग्ने झटिति तदाधराधरेन्द्रे निर्मेदुर्दृढमिह मदेन सर्वे
आविश्यद्रुतयुगनेऽपि सर्पराजे वैवश्यं परिशमयन्नविवृधस्तान् उद्धामभ्रमणजिवोन्नमद्गरीन्द्रन् यस्तैकस्थिरतरहस्ति पङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादय प्रमोदात् उद्भ्रान्ताननुवुरुपात्तपुष्पवर्षाः उद्दामभ्रमणजिवोन्नमद्गरीन्द्रन् यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्ताननुवुरुपात्तपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात् तव किल देवपारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदर्थे कारुण्यात् तव किल देवपारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमि नक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्णसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् उद्भ्राम्यद्बहुतिमि नक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्णसर्पराजः सम्राजन् भवनपुरेश पाहि रोगात्. ఈ 27వ దశకము 28వ దశకము టుగెదర్ అంటే ఒకటి తర్వాత ఇంకా ముగియలే. ఇక్కడ మందరగిరి యొక్క పర్వతం మధిస్తూ ఉన్నారు, క్షీరమదనం జరుగుతూ ఉంది. ఆ తర్వాత క్షీరమదనం చేసినప్పుడు ఏవి పుడతాయో వచ్చేటటువంటి 28వ దశకంలో మనం చదువుకుందాం. అందుకని దీని తర్వాత దీనికి నారాయణ అఖిల గురు కానీ శ్రీహరయే నమః అని కానీ చెప్పకూడదు. అందుకని ఇది 27వ దశకం సమాప్తం.